अभिवादये अहमस्मि यशि भारद्वाजः अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणे अस्मिन् अथ वार्ताः गतनिशीथे तमिलनाडुः पूर्व मुख्यमन्त्रिणः जयललितायाः निधनम् अभवत् चेन्नई स्थितस्य अपोलो चिकित्सालयस्य चिकित्सक दलेन अस्य उद्घोषणा विहिता सा 68 वर्षीया आसीत् रविवासरे हृदयाघातेन पीड़िता जयललिता गहने चिकित्सा कक्षे प्रविष्टा आसीत् जयललितायाः पार्थिव शरीरं समर्थकेभ्यः अंतिम दर्शनाय चेन्नय्यां राजाजी हॉल स्थले स्थापितम् अस्ति यत्र हि सुरक्षायाः दृढोपायाः समपकल्पिताः सन्ति जयललितायाः निधनेन सह तमिलनाडुराज्ये शोकः व्यापृतः जयललिता समर्थकाः शोकनिमग्नाः दरीदृश्यन्ते राज्यस्य मुख्यसचिवेन पीराम मोहन रावेन एकस्याम् अधिसूचनायां प्रतिपादितं यत् राज्ये सप्तदिनात्मकः शोकः भविष्यति जयललितायाः निधने राष्ट्रपतिः प्रणव मुखर्जी उपराष्ट्रपतिः हामिद अंसारी प्रधानमंत्री नरेन्द्र मोदी समेत्य दिग्गज नेतृभिः गहन शोकः प्रकटितः प्रधानमन्त्रिणा नरेन्द्र मोदिना स्वे ट्वीट सन्देश माध्यमेन प्रोक्तं यत् एतस्याः निधनेन भारतीय राजनीतौ गहन रिक्तता समुपजाता यस्याः क्षतिपूर्तिः न सम्भाव्यते दिवंगतात्मनः शान्तये प्रार्थयामि एआईडीएमके दलस्य वरिष्ठ नेता जयललितायाश्च निकटतमः ओ पन्नीर सेल्वमः तमिलनाडुः नूतनः मुख्यमंत्री संवृत्तः तेन राजभवन परिसरे मुख्यमंत्रित्वेन पदगोपनीयतायै शपथवचनम् अभिस्वीकृतम् तेन साकं 15 अन्येऽपि मन्त्रिणः शपथवचनम् गृहीतवन्तः शपथग्रहणात् पूर्वं सर्वैः नेतृभिः जयललितायै श्रद्धाञ्जलयः समर्पिताः सम्प्रति द्रुतवार्ताः विमुद्रीकरण प्रकरणे विपक्षिदलानां कोलाहलकारणेन गतदिने अपि संसदि गतिरोधः अवर्तत संसदः सदनद्वयस्य कार्याचरणस्य प्रारम्भे एव विपक्षिणां कोलाहलः सञ्जातः येन संसदः सदनद्वयमपि अद्यावधि यावत् स्थगितम् केन्द्रप्रशासनेन विनिर्णीतं यत् 5,000+ रूप्यकाणां प्रशासनिक व्यवहारः डिजिटल् इति अङ्गिकीय माध्यमेन भविष्यति वित्तमन्त्रालयेन सर्वे मन्त्रालयः अध्यर्थिताः यत् कर्मचारिणां वेतनं डिजिटल् इति अङ्कीकीय माध्यमेन प्रदद्युः गतदिने पेट्रोटेक् इति तेलवात्यन्धन सम्मेलनस्य उद्घाटनावसरे प्रधानमन्त्रिणा नरेन्द्रमोदिना प्रतिपादितं यत् देशस्य आर्थिकोन्नतये ऊर्जसां महती भूमिका वर्तते भारतम् ऊर्जसां स्रोतांसि परिपालयितुं निजकर्तव्यं पालयति केन्द्र प्रशासनं जनपद प्रशासनेभ्यः प्रोत्साहयति यत् तानि नागरिकान् डिजिटल् ट्रान्जेक्शन् इति अङ्कीकी धनव्यवहार माध्यमानाम् उपयोग विधातुं प्रोत्साहयन्तु एतदर्थं च जनपद अधिकारिणां प्रोत्साहनाय योजना वर्तते यूनियन बैंक ऑफ इंडिया इत्यनुसारेण विमुद्रीकरणानन्तरं दिसंबर मासस्य प्रथम सप्ताहे बैंकानां कस्यामपि शाखायां वेतनम् उद्दिश्य कापि समस्या नैव समागता डीडी न्यूज समवायेन सह वार्तायां बैंकस्य प्रबंध निदेशकेन अरुण तिवारिणा प्रोक्तं यत् विमुद्रीकरण निर्णयेन आगामि समये देशस्य अर्थव्यवस्थायां समुचित प्रभाव भविष्यति अवैध धन संग्रहकर्तीन् विरुद्ध कार्याचरणं विदधता प्रवर्तन निदेशालयेन धनवञ्चना प्रकरणे एक्सिस बैंकस्य काश्मीरी गेट शाखाया अधिकारिणौ निगृहीतौ बेंगलुरु नगरे अपि 5.5 कोटि रूप्यकाणां धनप्राप्ति प्रकरणे जनद्वयं निगडितम् गृहमन्त्रालयेन राष्ट्रिय राजमार्गेषु वाहन शुल्क स्थात्रेषु विधिव्यवस्थां दृढयितुं राज्य प्रशासनानि समादिष्टानि यत् तानि पर्याप्तारक्षिबलानां व्यवस्था कुर्वन्तु अपि च वाहनशुल्कं क्रेडिट डेबिट पत्राणां माध्यमेन स्वीकरणीयः ऐषमः टाइम मैगजीन नामाख्या पत्रिकायाः अन्तर्जालीय पाठिक निर्वाचनशैल्यां प्रधानमन्त्रिणा नरेन्द्रमोदिना प्रथमस्थानम् अधिगतम् एशिया चषक 2020 क्रिकेट श्रृंखलाया महिलावर्गे पाकिस्तानं विरुध्य भारतीय दलेन निर्णायकद्वन्द्वः विजितः लोकसभाध्यक्षया सुमित्रा महाजनवर्यया प्रोक्तं यत् भारतीय महिला क्रिकेट दलेन अस्माकं गौरवं प्रवर्धितम् भारतीय गोल्फ क्रीडकेन मुकेश कुमारेण पेनासोनिक ओपन एशिया टूर प्रतिस्पर्धा विजिता वार्ता संस्करणम् एतत् सम्पद्यते अधुना अभिनव वार्ताभिः सह पुनः उपस्थास्यामः भूयात् तावत् मङ्गलम्